अथ सप्तसप्ततितमः सर्गः। निकुम्भो भ्रातरम् दृष्ट्वा सुग्रीवेण निपातितम् प्रदहन्निव कोपेन वानरेन्द्रमुदैक्षत। ततः स्रग्दामसन्नद्धम् दत्त पञ्चाङ्गुलम् शुभम् आददे परिघम् धीरो महेन्द्रशिखरोपमम् हेमपट्टपरिक्षिप्तम् वज्रविद्रुमभूषितम् यमदण्डोपमम् भीमम् रक्षसाम् भयनाशनम् तमाविध्य महातेजाः शक्रध्वजसमौजसम् निननादविवृत्तास्यो निकुम्भो भीमविक्रमः पुरोगतेन निष्केण भुजस्थैरङ्गदैरपि कुण्डलाभ्याम् च चित्राभ्याम् मालया च सचित्रया निकुम्भो भूषणैर्भाति तेन स्म परिघेण च यथेन्द्रधनुषा मेघः स विद्युत्स्तनयित्नुमान् परिघाग्रेण पुस्फोटवातग्रन्थिर्महात्मनः प्रजज्वालसघोषश्च विधूम इव पावकः नगर्या विटपावत्या गन्धर्वभवनोत्तमैः सतारागणनक्षत्रम् सचन्द्रसमहाग्रहम् निकुम्भपरिघाघूर्णम् भ्रमतीव नभस्थलम् दुरासदश्च सञ्जज्ञे परिघाभरणप्रभः क्रोधेऽन्धनो निकुम्भाग्निर्युगान्ताग्निरिवोत्थितः राक्षसा वानराश्चापि न शेकुस्पन्दितुम् भयात् हनुमांस्तु विवृत्योरस्तस्थौ प्रमुखतो बली परिघोपमबाहुस्तु परिघम् भास्करप्रभम् बली बलवतस्तस्य पातयामास वक्षसि स्थिरे तस्योरसि व्यूढे परिघः शतधा कृतः विकीर्यमाणः सहसा उल्काशतमिवाम्बरे स तु तेन प्रहारेण न चचालमहाकपिः परिघेण समाधूतो यथा भूमिचलेचलः स तथाभिहतस्तेन हनूमान् प्लवगोत्तमः मुष्टिम् संवर्तयामास बलेनातिमहाबलः तमुद्यम्य महातेजा निकुम्भोरसि वीर्यवान् अभिचिक्षेप वेगेन वेगवान् वायुविक्रमः तत्र पुस्फोटवर्मास्य प्रसुस्राव च शोणितम् मुष्टिना तेन सञ्जज्ञे मेघे विद्युदिवोत्थिता स तु तेन प्रहारेण निकुम्भो विचचाल च स्वस्थश्चापि निजग्राह हनूमन्तम् महाबलम् चुक्रुषुश्च तदा सङ्ख्ये भीमम् लङ्कानिवासिनः निकुम्भेनोद्यतम् दृष्ट्वा हनूमन्तम् महाबलम् स तथा ह्रियमाणोऽपि हनूमांस्तेन रक्षसा आजघानानिलसुतो वज्रकल्पेन मुष्टिना आत्मानम् मोक्षयित्वाथ क्षितावभ्यवपद्यत हनूमानुन्ममाथाशु निकुम्भम् मारुतात्मजः निक्षिप्य परमायत्तो निकुम्भम् निष्पिपेश च उत्पत्य चास्य वेगेन पपातोरसि वेगवान् परिगृह्य च बाहुभ्याम् परिवृत्य शिरोधराम् उत्पाटयामास शिरो भैरवम् नदतो महत् अथ निनदति सादिते निकुम्भे पवनसुतेन रणे बभूव युद्धम् दशरथसुतराक्षसेन्द्रसून्वोर्भृशतरमागतरोषयोः सुभीमम् व्यपेते तु जीवे निकुम्भस्य हृष्टा विनेदुः प्लवङ्गादिशः सस्वनुश्च चचालेव चोर्वीपपातेव साद्यौर्बलम् राक्षसानाम् भयम् चाविवेश इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे सप्तसप्ततितमः सर्गः।